ॐ नमो भगवते वासुदेवाय। अथ एकविंशोऽध्यायः। विदुर उवाच स्वायम्भुवस्य च मनोर्वंशः परमसम्मदः कथ्यतां भगवन् यत्र मैथुनेनैधिरे प्रजाः प्रियव्रत उत्थानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतुः सप्तद्वीपवतीं महीम् तस्य वै दुहिता ब्रह्मन् देवहूती दिवि श्रुता पत्नी प्रजापतेरुक्ता कर्धमस्य त्वया नघ तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्ज कदिता वीर्यं तन्मे शुश्रूषवेवथ रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणसुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीम् मैत्रेय उवाच प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां समादश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रभेदे हरिं भक्त्या प्रपन्नवरदासुषं तावत् प्रसन्नो भगवान् पुष्कराक्षकृते युगे दर्शयामास तं शब्दः शाब्दं ब्रह्म ददद्वपुः सतं विरजमर्घाभं सिदपद्मोत्पलश्रजं स्निग्धनीलालगव्रात वक्त्राब्जं विरजोऽम्बरं किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनकं मनस्पर्शस्मिथेक्षणं विन्यस्तचरणाम्बोजम् अंसदेशे गरुत्मतः दृष्ट्वा के अवस्थितं वक्षश्रियं कौस्तुभकन्धरं जातहर्षोपदन्मूर्ध्ना क्षिदौ लब्धमनोरथः गीर्भिस्तु अभ्यगृणात् प्रीतिः स्वभावात्मा कृताञ्जलिः ऋषिरुवाच जुष्टं पदात्या किल सत्वरासेः सांसिध्यमक्ष्णोस्तव दर्शनान्नः यद्दर्शनं जन्मभिरीड्य सद्भिः आशासदे योगिनो रूढयोगाः ये मायया ते हदमेधसस्त्वत् पादारविन्दं भवसिन्धुबोधम् उपासते कामलवाय तेषां राशीशकामान् निरयेऽपि ये स्युः तथा स चाहं परिवोढुकामः समानशीलां गृहमेतधेनुम् उपेयिवान्मूलम् अशेषमूलं दुराशयः कामदुःखाङ्घ्रिपस्य प्रजापतेस्ते वचसाधीशतन्त्या लोकखिलायं कामहतोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्ल अनिमिषाय तुभ्यम् लोकान् च लोकान् अगधान् पशून् च हित्वा श्रितास्ते चरणादपत्रम् परस्परं त्वद्गुणवादसीतु पीयूषनिर्यापितदेहधर्माः न ते जराक्षभ्रमिरायुरेषां त्रयोदशारं त्रिशतं षष्टिपर्व षण्मेऽन्यनन्तच्च दियत्रिणापि करालस्रोतो जगदाचित्यधावत् एकस्वयं सञ्जगदस्य सृक्षया द्वितीययात्मन् अधियोगमायया सृजस्यथ पासि पुनर्ग्रशिष्यसि यथोर्ननाभिर्भगवन् स्वशक्तिभिः नैतत्पदाधीशपदं तवेप्सितं यन्मायया नस्तनुषे बोधसूक्ष्मम् अनुग्रहायास्तु अभियर्हि मायया लसत्तुलस्या तनुवा विलक्षितः तं त्वानुभूत्योपरदक्रियार्थं स्वमायया वर्तितलोकतन्त्रं नमाम्यभीक्ष्णं नमनीय पादसरोजम् अल्पीयसि कामवर्षम् ऋषिरुवाच इत्यव्यलीकं प्रणुदोऽब्जनाभः तमाबभाषे वचसामृतेन सुपर्णपक्षोपरि रोचमानः प्रेमस्मितोद्वीक्षणविभ्रमद्भ्रूः श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोचितत् यदर्थम् आत्मनियमैः
त्वयैवाहं समर्चितः न वै जातु मृषैव स्याद् प्रजाध्यक्षमदर्हणं भवद्विदेषु अतितरां मयि सङ्गृपितात्मनां प्रजापतिः सुतः सम्राट् मनुर्विख्यातमङ्गलः ब्रह्मावर्तं यो दिवसन् शास्ति सप्तार्णवां महीं स चेह विप्रराजऋषिर्महिष्या शतरूपया आयास्यदि दिदृक्षुः त्वां परश्वो धर्मकोविदः आत्मजामसितापाङ्गीं वयशीलगुणान्वितां मृगयन्तीं पतिं दास्यति अनुरूपाय ते प्रभो समाहितं ते हृदयं यत्रे मान् परिवत्सरान् सा त्वां ब्रह्मन् नृपवधूः काममासु भजिष्यति या दत्त आत्मभृतं वीर्यं नवधा प्रसविष्यति वीर्ये त्वदीये ऋषय आदास्यन्ति अञ्जसात्मनः त्वं च सम्यक् अनुष्ठाय निदेशम् उषत्तमः मयि तीर्तिकृता शेषक्रियार्थो मां प्रभत्स्यसे कृत्वा दयां च जीवेषु दत्त्वा च अभयमात्मवान् मय्यात्मनां सह जगत् द्रक्ष्यस्यात्मनि चाभिमां सहाहं स्वांशकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहितां मैत्रेय उवाच एवं तम् अनुभाष्याद भगवान् प्रत्यकक्षजः जगाम बिन्दुसरसः सरस्वत्या परिश्रितात् निरीक्षतस्तस्य ययावशेष सिद्धेश्वराभिष्टुतसिद्धमार्गः आघर्णयन् पत्ररथेन्द्रपक्षैरुच्चारितं स्तोमम् उतीर्णसाम अत सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्ते स्म बिन्दुसरसि तं कालं प्रतिपालयन् मनुस्यन्दनमास्ताय शातकौम्भपरिच्छदम् आरोप्य स्वां दुहितरं सभार्य पर्यटन्महीं तस्मिन् सुधन्वन्नहनि भगवान् यत्समादिशत् उपायादाश्रमपदं मुने शान्तव्रतस्य तत् यस्मिन् भगवतो नेत्रान् न्यपतन् अश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्नेऽर्पितया वृषं तद्वै बिन्दुसरो नाम सरस्वत्या परिप्लुतं पुण्यं शिवामृतजलं महर्षि गणसेवितं पुण्यद्रुमलताजालैः कूजत् पुण्यं मृगद्विजैः सर्वऋतुफलपुष्पाढ्यं वनराजिश्रियान्वितं मत्तद्विजगणैर्गुष्टं मत्तभ्रमरविभ्रमं मत्तबर्हि नाटाटोपम् आह्वयन्मत्तकोकिलं कदम्बचम्बघाशोक करञ्जबहुलासनैः कुन्दमन्दारकुडचैर्च्यूतपोतैरलङ्कृतं कारण्डवैप्लवैर्हंसैः कुररैर्जलकुक्कुटैः सारसैश्चक्रवाकैश्च चकोरैर्वल्गुगूजितं तथैव हरिणैक्रोडैः स्वाविद्गवयकुञ्चरैः गोपुच्छैर्हरिभिर्मर्कैर्नकुलैर्नाभिभिर्वृतं प्रविश्य तत्तीर्थवरम् आदिराजः सहात्मजः ददर्श मुनिमासीनं तस्मिन् हुदहुताशनं विद्योतमानं वपुषा तपसी उग्रयुजाचिरं नादिक्षामं भगवतः स्निग्धापाङ्क अवलोकनात् तद्व्याहृतामृतकला पीयूषश्रवणेन च प्रांशुं पद्मफलसाक्षं जटिलं चीरवाससम् उपसंश्रिध्य मलिनं यथार्हणम् असंस्कृतम् अथोडजमुपायादं नृदेवं प्रणतं पुरः सपर्यया पर्यगृह्णात् प्रतिनन्द्यानुरूपया गृहीतार्हणमासीनं संयतं प्रीणयन् मुनिः स्मरन् भगवदादेशम् इत्याह श्लक्ष्णया गिराम्
नूनं सङ्क्रमणं देव सतां संरक्षणाय ते वधाय च सतां यस्त्वं हरेः शक्तिर्हि फालिनी यो अर्गेन्दु अग्नि इन्द्रवायोनां यमधर्मप्रचेतसां रूपाणि स्थान आदत्से तस्मै शुक्लाय ते नमः न यदा रथमास्ताय जैत्रं मणिगणार्पितं विस्फूर्ज चण्डको दण्डो रथेन त्रासयन्नघान् स्वसैन्यचरणक्षुण्णं वेपयन्मण्डलं भुवः विकर्षन् बृहतीं सेनां पर्यटस्यंशुमानिव तदैव सेतवः सर्वे वर्णाश्रमनिबन्धनाः भगवत् रचिता राजन् विद्येरन् बददस्युभिः अधर्मश्च समेदेत लोलुपैर्व्यङ्कुशैर्नृभिः शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनङ्क्ष्यति अथाभिपृच्छे त्वां वीर यदर्थं त्वमिहागतः तद्वयं निर्व्यलीकेन प्रतिपत्यामहे हृदा। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।